सीतापते विधि कदाचिदको महाराजा भण्डारितो मृधरिते धमुनीन्द्र न आनन्दते धमुनि वंशयतीन्द्रपूज्य श्रीमूलरामवता तव सुप्रभातम् सीतापते विधि कदाचित् महाराजा भण्डारितो न्द्रपीठमुनिवंशयतीन्द्र पूज्य श्रीमूलराम भवता तव सुप्रभातम् श्रीरामदूतहनुमान्यधुना दास श्रीभीमसेन वरदौप्यगुरवतार श्रीव्यासकृत्प्रियतमामितशुद्धबुद्धे श्रीमध्वराज भवता सुप्रभातम् ब्रह्मा ज्ञयादितिकुले बभुजोषपूर्णे जातोऽपि भक्तिभवितो भुवयं समस्तम् योऽपि भनो दिविशदाम्बरशन्तु करुणा श्रेनाघवे न भवता तव सुप्रभातम् वैद्येश्वरं हरिविरोधिहिरण्यतम् योनिनयो हरिपदं पितरं स्वभत्या रत्नागमद्य हरिसम्भव कारणात्मन् श्रीराघवेन्द्रभवता तव सुप्रभातम् सोमाद्वयोद्भव समस्तसुराजमौले भूभारसंहरणतोषितकृष्णमुहूर्ते बाह्लिकराज बहुरा